तनयं विभुं वन्दे सर्वसुराराध्यं विघ्नेशं सर्वकामदम् मत्स्यकूर्मवराहादिरूपिणं विश्वरूपिणं सदा शङ्काचक्रादिधारिणं विष्णुमाश्रये नारायणं परात्मानं मुरारिं गरुडध्वजम् लक्ष्मीनिवासं वन्देऽहं कञ्चाशक्तिनवाससम् किरीटमक्तिभवचक्रपङ्कजगदाधरम् आरजालवरकौस्तुभाभरणभूषितं गरुडवाहनम् नारदादिपरिसेवितं तुनुजवैरिणं कमलजापतिम् क्षीरसागरशयानमादिपुरुषं स्मराम्यहमहर्निशम् इति वन्दनम् श्रीमद्भागवते षष्ठस्कन्धे अष्टमोऽध्यायः ज्ञानम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। राजोवाच यया गुप्तः सहस्राक्षः समाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्याबुभुजे श्रियम् भगवन्तन्नमाख्यादिवर्म नारायणात्मकम् यदा तदा इनः शत्रून् मुक्तो जयन्मृते श्रीशुक उवाच कृतो पुरोहितस्वाश्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माण तदिहैकमनाशृणु विश्वरूप उवाच कौतागृहाणि राचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाद्यतः शुचिः नारायणमयं वर्म सन्नह्ये भय आगते पादयोजानुरोरूर्वोरुदरे हृद्यधोरसि ोङ्कारादीदिन्यसेत् ॐ नमो नारायणायेति पर्ययमतापिब करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्कुशपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यात् नकारं सर्वसन्धिषु नकारमस्रमुद्दिश्य मन्त्रमूर्तिर्भवेत् बुधः सविसर्गं पठन्तं तत्सर्वदिक्षुर्विनिर्दिशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिर्युतम् विद्यातेजस्तपो मूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां यसां त्रिपद्मः पदकेन्द्रपृष्ठे धरालि शर्मासि ततेषु चापपाशान् ददान्योष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्य मूर्तिर्ज्ञातो गणेभ्यो वदनस्य पाशात् स्थलेषु मायावटुवामनोऽभ्यात् त्रिविक्रमः तु विश्वरूपः दुर्गेश्वरव्याधिमुखादिषु प्रभुः पायान्यसिंहो सरयूथपारिः विमुच्यतो यस्य महाट्टहासं दिशोलिनेदुर्न्यपदंशगर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंश्रयोन्नीतधरोवराः रामो त्रिकूटेष्वत विप्रवासे स लक्ष्मणोऽभ्यात् भरताग्रजो मामुग्रधर्मादखिलात्
शीर्षामां पतिदेवहेलनान् देवर्षिवर्यः पुरुषार्चनां दरात् कूर्मो हरिर्मां निरयात शेषात् धन्वन्तरिर्भगवान् पात्वपत्यात् त्वन्द्वाभयादृशभो निर्जितात्मा यज्ञस्य योगादवदाज्जनान्दात् बलोगणात् क्रोधवशादहीन्द्रः द्वैवायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किकले कालमनात् प्रभातु धर्मावनायोरुकृतावतारः मां केशवोगदया प्रादरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायण प्राण उदात्त शक्तिः मध्यन्दिने विष्णुरवीन्द्रवाणिः देवोपराह्ने मधुमोग्रजन्मा सायं कृतामारुमाधवो मां दोषे ऋषिकेश उदार्धरात्रे निशीतयेवो मधुपद्मनाभः श्रीवत्सधामापररात्र ईशः प्रत्यूष ईशोऽधिकरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्दानलतिग्मदेवी ग्रहसमन्तात् भगवत्प्रयुक्तम् दन्तद्यरिसैन्यमाशु कक्षं यदा वातसखो हुताशः गदेश निस्पर्शन निस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यजिनः प्रियासि कूष्माण्डवैनायक यक्ष रक्षः भूतग्रहांश्चूर्णय चूर्णयादीन् त्वं यादुधान प्रमद प्रेतमातृपिशाच प्रग्रह घोरदृष्टीन् धरेन्द्र विद्रावय कृष्णपूरितो भीमस्वरोरे हृदयानि कम्पयन् त्वं दिग्मधारासि वरारिसैन्यम् ईशप्रयुक्तो मम चिन्ति चिन्ति चक्षूंसि चर्म चक्षकचन्द्र चादय विषामघोरां हरपापचक्षुषा यन्नो भयं ग्रहेभ्यो भूतेभ्यो नृभ्येव च सरीसृपेभ्यो दंश्रुभ्यो भूतेभ्यो मोभ्येव वा सर्वाण्येतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रदीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्यो हरेर्नामरूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेन वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्न सदा सर्वत्र सर्वतः विदिक्षु दिक्षोर्ध्वमतः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन
वेदमाख्यातं वर्म नारायणात्मकम् विशेष्यस्य च सायेन दंशितो सुरयूथवान् मानस्तु यं पश्यति चक्षुषा पदाभासं स्पृशेत् सत्यः सात्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यात् धारयतो भवेत् राजतस्युग्रहादित्यो व्याघ्रादित्यश्च दरिदिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वान्तं च हौसमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकता ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत् सत्यः स विमानोऽद्यवाक्षिराः सवालकिल्यवचनादस्तीं ज्ञानाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा कामस्वमन्वगात् श्रीशुक उवाच ययिकं शृणुयात् काले यो धारयति चाकृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एकां विद्यामविदतो विश्वरूपात् शतक्रतुः त्रैलोक्यरश्मीं बुभुजे